अथ किलकम्। ॐ अस्य श्रीकिलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वतीदेवता श्रीजगदम्बा प्रीत्यर्थं सप्तशतीपाठागत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदीदिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सौमार्धधारिणे। सर्वमेतद्विजानी यान्मन्त्राणामपि किलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रौ नौषधं तत्र न किञ्चिदपि विद्यते। विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः। कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं। स्तोत्रं वै चण्डिकायास्तु तश्च गुप्तं चकारसः। समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणां। सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण किलेन महादेवेन किलितं। यो निष्किलां विधायैनं नित्यं जपति संस्फुटं। स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः। न चैवाप्यततस्तस्य भयं क्वापीह जायते। नापमृत्युवशं याति मृतो मोक्षं वाप्नुयात्। ज्ञात्वा प्रारम्भ्य कुर्वीत न कुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नम् इदं प्रारम्भ्यते बुद्धैः। सौभाग्यादि च यत्किञ्चिद् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यम् इदं शुभं। शनैस्तु जाप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चिकैः भवत्येव समग्रापि ततः प्रारम्भ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः। ॐ श्रीदेव्याः किलकस्तोत्रं सम्पूर्णम्।